नमो नमः। सर्वेभ्यः सादरं प्रणामः। अद्य अहं पुण्यसलिलयाः नर्मदायाः महत्त्वं प्रति स्वविचारान् प्रकटयितुम् इच्छामि। नर्मदा भारतस्य पवित्रा नदी अस्ति। एषा रेवा इति नाम्ना अपि ज्ञायते। अस्याः उद्गमः मेकल्पर्वतात् भवति। पुराणेषु कथितं यत् गङ्गायाः स्नानेन यत् पुण्यं प्राप्यते तत् नर्मदायाः केवलं दर्शनेन एव लभ्यते। नर्मदा केवलं नदी न अपितु कोटिशः जनानां जीवनधारिणी अस्ति। एषा मध्यप्रदेशस्य गुर्जर राज्यस्य च जीवनरेखा कथ्यते। अस्याः जलेन कृषिः, विद्युत् उत्पादनं, पानजलं च लभ्यते। नर्मदायाः तटे अनेकानि तीर्थस्थानानि सन्ति, यथा ओंकारेश्वरं, ममलेश्वरं, कुबेरेश्वरं च। नर्मदा परिक्रमा अस्माकं संस्कृति विशिष्टा परम्परा भवति। नर्मदा विश्वस्य एकमात्रा नदी अस्ति यस्याः परिक्रमा भवति। अहं गौरवम् अनुभवामि यत् अस्माकं गजानन आश्रमः नर्मदा तटे मालसर तीर्थक्षेत्रे स्थितः अस्ति। अन्ते अहं प्रार्थयामि त्वदीयपादपङ्कजं नमामि देवि नर्मदे। अस्माकं कर्तव्यम् अस्ति यत् वयम् एतां प्रदूषणमुक्तां रक्षेम। धन्यवाद। जयतु संस्कृतं, नर्मदे हर।